वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशाला पक्षतः सर्वेषां सर्वासां च कृते स्वागतं सुस्वागतं व्यहरामि। अहम प्रोफेसर किशोर चंद्र पाढ़ी। इदं प्रथमं पत्रं ग्रंथस्य नाम लघुशब्देन्दुशेखरः। संज्ञाप्रकरणस्य पूर्वत्रासिद्धम् इति सूत्रमाधृत्य अधुना विचारः उपस्थाप्यते। अस्य पाठस्य मुख्यांशाः एवं भवन्ति। सूत्रार्थः, अस्य सूत्रस्य अधिकारत्वे फलम्, अधिकारत्वे वाक्यार्थबोध प्रकारः, कार्यासिद्धत्व पक्षः, शास्त्रासिद्धत्व पक्षः, पूर्वत्र न इति न्यासे दोषः। आदौ उपक्रमः। पाणिनिना अष्टाध्यायी ग्रंथो विरचितः। सरलया मनोरमया च शैल्या सूत्राणि प्रणीतानि तेन। पाणिनिना सूत्राणां लघुकरणं विहितम्। आवश्यकानां शब्दानाम् आवृत्तिं परिहाय अनुवृत्त्या सूत्राणि एकत्र बध्नाति। पाणिनिना अष्टाध्याय्यां विशिष्टसूत्रक्रमो अनुसृतः। परबल्यस्त्वस्थापनार्थं विप्रतिषेधे परं कार्यम् इति सूत्रं रचितम्। किंच त्रिपाद्याः सपादसप्ताध्यायी दृष्ट्या असिद्धत्वस्थापनार्थं पूर्वत्रासिद्धम् इति सूत्रं निर्माय विशिष्टः क्रमः अनुसृतो भवति। अष्टाध्याय्याम् कियन्ति अधिकारसूत्राणि कृतानि। क्वचित् सम्पूर्णसूत्रस्य कुत्रचित् च कस्यचन अंशस्य आवृत्तिः कृता। पूर्वत्रासिद्धम् इति अधिकारसूत्रम्। विधिसूत्र एकवाक्यतया बोधजनकत्वम् अधिकारत्वम्, अथवा स्वदेशे वाक्यार्थबोधकम् उत्तरसूत्रेषु स्वघटकपदसम्पर्कम् अधिकारसूत्रम्। अधिकार शब्दो भावसाधनः कर्मसाधनो वा। अधिकरणम् अधिकारः अथवा अधिक्रियते उत्तरोत्तरं संबध्यते इति अधिकारः। लोके तु अधिकारो नाम विनियोगः। पतंजलिना अधिकार शब्देन प्रतियोगम उपस्थापनम उच्यते। अधुना सूत्रार्थः विविच्यते। अत्र सूत्रे पदद्वयम् अस्ति। पूर्वत्र इत्येकं पदम्, असिद्धम् इति अपरं पदम्। पूर्व युक्तङ्गे इत्यत्र सप्तम्यास्त्रल् इति त्रल् प्रत्यये पूर्वत्र इति रूपं निष्पन्नम्। तदितश्च सर्वविभक्तिः इति सूत्रेण तस्य अव्ययसंज्ञा भवति। न सिद्धम् असिद्धम् नहि तत्पुरुष समास। पूर्वत्र इति अव्ययपदम्, असिद्धम् प्रथमान्तं पदम्। पूर्वत्रासिद्धम् इति सूत्रम् अष्टाध्याय्याम् अष्टमाध्यायस्य द्वितीयपादस्य प्रथमं सूत्रम्। अस्मात् सूत्रात् पूर्वं सप्त अध्यायाः एकः पादश्च सप्तानाम् अध्यायानां समाहारः
सप्ताध्यायी अत्र दिगु समास अकारान्तोत्तर पद दिगु स्त्रियाम इष्ट इत्यनेन स्त्रीत्वे दिगोः इति सूत्रेण ङिप् प्रत्यये सप्ताध्यायी इति पदं निष्पन्नम्। पादेन सहिता सप्ताध्यायी सपाद सप्ताध्यायी त्रयाणां पादानां समाहारः त्रिपादी। पाणिनि व्याकरणे अष्टौ अध्यायाः सन्ति। पूर्वत्वस्य परत्वे नित्यसाकाङ्क्षतया परम् इति लभ्यते। पूर्वत्वं परत्वञ्च सापेक्षत्वात् किञ्चित् अपेक्ष्य भवति। कस्मात् पूर्वं कस्याश्च परम् इति आकाङ्क्षायां पूर्वत्रासिद्धम् इति सूत्रतः पूर्वम् अतएव परं शास्त्रं गृह्यते। पूर्वत्र इत्यत्र यस्य च भावेन भावलक्षणम् इति सूत्रेण सप्तमी विहिता। तथा च अस्मात् पूर्वस्मिन् शास्त्रे कर्तव्ये अस्मात् परं शास्त्रम् असिद्धम् इत्यर्थः सुपपन्न। अर्थात् सपाद सप्ताध्यायीस्त सूत्र अपेक्षया त्रिपादिस्थानां परेषां सूत्राणाम् असिद्धत्वं बुध्यते। अस्य अधिकारत्वे कीदृशः सूत्रार्थः भवेत् इति आलोच्यते। षड्विधेषु सूत्रेषु यदि इदं सूत्रं विधायकम् एव स्यात् तदा पूर्वत्र नाम सपाद सप्ताध्यायं प्रति परं त्रिपादी असिद्धा स्यात् इत्यर्थः एव लभ्यते। पूर्वत् त्रिपादिस्थ सूत्र दृष्ट्या परत्रिपादिस्थ सूत्रं न असिद्धम्। अस्य अधिकारत्वे सत्येव त्रिपाद्याम् अपि पूर्वं प्रति परं शास्त्रम् असिद्धम् इत्यर्थस्य लाभो भवति। इदं सूत्रं स्वातन्त्र्येण किञ्चित् न विधत्ते, किन्तु उत्तरोत्तरेण सम्बध्य वाक्यैकवाक्यतया असिद्धत्वम् आरोप्यते। अस्य अधिकारत्वे फलम् उपस्थाप्यते। अस्य अधिकारत्वे फलं भवति गुधुङ्मानिति रूपसिद्धिः। अस्य अयम् आशयो यत् गोदुः प्रातिपदिकात् मतु प्रत्यये दादे धातोर्घ इति सूत्रेण हकारस्य घकारादेशे छलां यशन्ते इति सूत्रेण घकारस्य गत्वादेशे यरनुनासिक नुनासिको वा इति सूत्रेण गकारस्य वकारादेशे झस् प्रत्याहार वर्णाभावात् एकाचो वशो भस् झसन्तस्य सद्घो इति सूत्रेण भस् भावो न स्यात्। अर्थात् गोदूः घटकस्य दकारस्य धकारो न प्राप्नोति, यतः अंतरंगत्वात् भस्भावात् प्राक् जस्त्वम् अनुनासिकत्वं च विधीयते। यदि इदम् अधिकारसूत्रं स्यात् तदा त्रिपाद्यामपि पूर्वं प्रति परं शास्त्रम् असिद्धम् इति अर्थः लब्धः। तेन एकाच वशो भस् सूत्रदृष्ट्या जस्त्व अनुनासिकत्वयोः परत्रिपादिस्थत्वात् असिद्धत्वं बुध्यते।
तथा च एकाचो वशो भस् इति सूत्रेण भस् भावे दकारस्य धकारादेशे गोधुङ्मान इति रूपं सिद्धं भवति। यदि विधिसूत्रं स्यात् तर्हि गोधुङ्मान इति रूपं न स्यात्। अधिकारत्वे फलं भस्भाव सिद्धि रूपं न भवति, अपितु गोधुङ्मान इत्यत्र वत्वाभावः फलं बोध्यम् इत्यपि उक्तम्। गोधूमत् इति स्थिते दादे धातोर्घ इति सूत्रेण हकारस्य घकारादेशे कृते निरवकाशत्वात् जस्त्व अनुनासिकत्वाभ्यां पूर्वं झयः इति सूत्रेण बत्वम् आपाद्येत। अधिकारत्वे तु झयः सूत्रदृष्ट्या घत्वस्य असिद्धत्वात् झय प्रत्याहार वर्णभावात् बत्वं न स्यात्। अतएव नागेशेन वस्तुतः बत्वम् आपादितम् इति उक्तम्। बत्वापादनम् असंगतम् इति शंका उत्थाप्यते। दादे धातुर्घ इति सूत्रेण घत्वादेशस्य अनन्तरं झयः सूत्रेण बत्वापत्तिः स्यात् इति यः दोषः आपतितः स न समीचीनः इति शंका जागर्ति। यतः झयः सूत्रस्य अपेक्षया झलां झषन्ते यरनुनासिक नुनासिको वा इति जस्त्व अनुनासिक विधायक शास्त्रयोः परत्वात् विप्रतिषेधे परं कार्यम् इति परिभाषया बत्वशास्त्रस्य बाधो जायते। अतः मतु प्रत्यय घटकस्य मकारस्य बकारादेशः झयः सूत्रेण न स्यात् इति शंका आगच्छति। अस्याः शंकायाः समाधानं क्रियते अधुना। विप्रतिषेधे परं कार्यम् इति सपाद सप्ताध्यायीस्थं सूत्रम्। बत्व जस्त्व अनुनासिक विधायकानि त्रीणि अपि सूत्राणि त्रिपादिस्थानि सन्ति। अतः सपाद सप्ताध्यायीस्थ सूत्र दृष्ट्या त्रिपाद्याः असिद्धत्वात् विप्रतिषेधे परं कार्यम् इति सूत्रं त्रिपाद्यां न प्रवर्तते। त्रिपादिस्थेषु सूत्रेषु विरोधे सति पूर्वसूत्र दृष्ट्या परसूत्रस्य असिद्धत्वात् परेण त्रिपादिस्थ सूत्रेण पूर्वस्य बाधो न संभवति। अतएव पूर्वत्रा सिद्धे नास्ति विप्रतिषेध अभावात् उतरस्य इति वार्तिककारेण कात्यायनेन उक्तम्। पूर्वत्रा सिद्धे नाम त्रिपाद्यां नास्ति विप्रतिषेधः अर्थात नास्ति बाध्यबाधक भावः। किं कारणम्? उत्तरस्य पूर्वस्य अभावात् असत्वात् इति अर्थः। अनेन वार्तिकवचनेन प्रतीयते यत् यथोद्देशपक्षत्वमेव विप्रतिषेध परिभाषायाः न तु कार्यकालत्वम्। यदि कार्यकालपक्षे अस्याः परिभाषायाः प्रवृत्तिः स्यात् तदा विप्रतिषेधसूत्रदृष्ट्या परस्य सूत्रस्य असिद्धत्वेपि परशास्त्रदृष्ट्या विप्रतिषेधशास्त्रस्य
असिद्धत्वं नास्ति। अतः परसूत्रेण विप्रतिषेधसूत्रस्य आकर्षणं संभवति। तस्मात् विप्रतिषेधसूत्रे कार्यकालपक्षो न श्रीयते इति सिद्धान्तितम्। अतएव भाष्ये बत्वम् एव आपादितम् इति उक्तम्। अस्य अधिकारत्वे वार्तिक प्रमाणम् उपस्थाप्यते। स्तुत्वं धुटी सिद्धं वाच्यम् इति वार्तिकं कात्यायनेन पठितम्। अर्थात धुटी कर्तव्ये स्तुत्वं सिद्धम् इति वक्तव्यम्। वार्तिकमिदम् अपि अधिकारत्वे एव चरितार्थम्। यतः स्तोश्चुनाश्चु डस्सी धुट् इति उभयमपि त्रिपादिस्थसूत्रम्। डस्सी धुट् इति पूर्वसूत्रम्, स्तोश्चुनाश्चुः इति परसूत्रम्। त्रिपाद्यं पूर्वसूत्रदृष्ट्या परसूत्रस्य असिद्धत्वात् धुट् कर्तव्ये स्तुत्वम् असिद्धं भवति। अतः धुटी कर्तव्ये स्तुत्वस्य असिद्धत्व विधानं सफलम्। अर्थात अधिकारत्वे स्तुत्वस्य असिद्धत्व वारणाय वार्तिकम् आवश्यकम्। विधिसूत्रे तु द्वयोः सूत्रयोः त्रिपादिस्थत्वेन असिद्धत्वमेव न प्राप्नोति। अतः सिद्धत्व विधानं व्यर्थं स्यात्। अस्य अधिकारत्वे वाक्यार्थबोध प्रकारः प्रस्तूयते। अस्य पूर्वत्रासिद्धम् इति सूत्रस्य अधिकारत्वे त्रिपादिस्थेषु सूत्रेषु अस्य सूत्रस्य उपस्थितिर्भवति। तत्र उपस्थित्या पूर्वस्मिन् कर्तव्ये त्वम् असिद्धं भव इति अर्थो बोध्यते। तथा च अस्मात् एव अधिकारात् असिद्धत्व प्रतिपादनात् स्वदेशे पूर्वत्रासिद्धम् इत्यस्य वाक्यार्थबोधो नावश्यकः। वस्तुतः स्वदेशे वाक्यार्थबोधे फलाभावेपि पदार्थ उपस्थितौ वाक्यार्थबोधे प्रतिबंधकाभावात् वाक्यार्थबोधो भवत्येव। क्वचित् सपाद सप्ताध्याय्याः पूर्वत्वं, क्वचित् सूत्रांतर संहितायाः पूर्वत्वं निश्चेतव्यम्। यथा न लोपः प्रातिपदिकन्तस्य इति सूत्रदृष्ट्या कस्यापि तलिपादिकस्य असिद्धत्वं फलाभावात् न बाध्यते। तत्र सपाद सप्ताध्याय्याः एव पूर्वत्वेन ग्रहणं भवति। क्वचित् अन्यत्र त्रिपादिस्थे सूत्रे अस्य उपस्थितौ त्रिपादिसूत्रान्तरेण संहितायाः सपाद सप्ताध्याय्याः पूर्वशब्देन ग्रहणं भवति। पदैकवाक्यतया अन्वयस्वीकारे दोषः प्रदर्श्यते। अधुना यत्र पूर्वत्रासिद्धं सूत्रस्य उपस्थितिर्भवति तत्र वाक्यभेदेन अन्वयो भवति। अर्थात वाक्यैकवाक्यतया अन्वयः भवति। यथा होढ इति सूत्रं त्रिपाद्यां पठितं, तत्र पूर्वत्रासिद्धं सूत्रम् उपतिष्ठते। तत्र हस्य ढो भवति। इदं च शास्त्रं पूर्वत्र असिद्धम् इत्यर्थो भवति। अर्थात पूर्वस्मिन् कर्तव्ये त्वम् असिद्धं भव इत्यर्थः।
किंतु हस्य असिधत्व विशिष्टो ढो भवति इति पदैकवाक्यतया अन्वयो न भवति। पदैकवाक्यतया अन्वय स्वीकारे नमुने इति सूत्रम व्यर्थम स्यात्। पदैकवाक्यता पक्षे अदशोषे दादोर्दोमः इति सूत्रेण असिधत्व विशिष्ट मुत्वस्य विधानेन नमुने इत्यनेन सूत्रेणापि असिद्धत्व विशिष्ट मुत्वस्य एव प्रतिषेधात्। अमुना इत्यत्र मुभावो न स्यात्। अतः वाक्यैकवाक्यता कल्प्यते। तथा च अदशो इत्यनेन मुत्वं विधीयते। इदं च मुत्वं पूर्वस्मिन् कर्तव्ये असिद्धं भवति इत्यर्थः। अतः न मुने इति सूत्रेण नाभावे कर्तव्ये मुत्वं न सिद्धम् इति निषेधः उपपन्नः। उच्छर्गशास्त्र दृष्ट्या अपवादशास्त्रस्य असिद्धत्व शंका उपस्थाप्यते। त्रिपाद्यां पूर्वं प्रति परं शास्त्रम् असिद्धम् इति स्वीकारे अपवादशास्त्रस्य सर्वत्र असिद्धत्वे उच्छर्गसूत्र दृष्ट्यापि असिद्धत्वं स्यात्। यदि अपवादे पूर्वत्र इत्यस्य अप्रवृत्तिः कल्प्यते तदा शास्त्रांतर अपेक्षया अपि असिद्धत्वं न स्यात् इति शंका उदेति। अधुना समाधानं क्रियते। सूत्रे पूर्वत्र शब्दः तत्तद विशेष सूत्राणां संग्राहक शृंगग्राहिकया एव तत्तद शास्त्रं प्रति तस्य असिद्धत्वं प्रतिपाद्यते। का मे गौः इति पृष्टे यथा शृंगं गृहीत्वा बोधयति यं मे गौः इति, तथैव अत्रापि पूर्वत्व उपलक्षित धर्मावच्छिन्नं नामग्राही त्रिपादिस्थं तत्तद शास्त्रम् अनुद्य तस्य यत्र अनुवृत्तिः तस्य असिद्धत्वं प्रतिपाद्यते। एवंच उच्छर्गसूत्र अतिरिक्तस्य पूर्वशब्दः अत्र संग्राहकः। तेन यं प्रति यस्य अपवादत्वं तत्र असिद्धत्वं नास्ति, परन्तु अन्यत्र असिद्धत्वं भवत्येव। यथा हूढ इति उच्छर्गसूत्रं, दादे धातुर्घ इति अपवादसूत्रं। यदि हूढ इत्यस्य पूर्वत्रिपादिस्थत्वात् दादे धातुर्घ इत्यस्य असिद्धत्वम् अस्ति, अस्य असिद्धत्वे दादे धातुर्घ इति सूत्रं व्यर्थं स्यात्। अतः असिद्धत्वाभावः कल्प्यते, परन्तु झयः इति सूत्रं प्रति दादे धातुर्घ इति सूत्रस्य असिद्धत्वं भवत्येव। अधुना असिद्ध शब्दस्य अर्थः प्रतिपाद्यते। सिद्धं निष्पन्नं प्रवृत्तम् इत्यर्थः। तद्भिन्नम् अनिष्पन्नम् अप्रवृत्तम्। सिद्धे शब्दार्थ संबंध इति वार्तिके सिद्ध शब्दस्य अर्थो भवति नित्यः। असिद्धम् अनित्यम् इति अर्थः कथं न गृह्यते इति आशंक्य नागेशः समाधते यत् सिद्धं च प्रत्ययविधौ
इत्यादौ निष्पन्ने रूपे अर्थे सिद्ध शब्दस्य प्रयोग दृष्टः। शास्त्रे आहार्य बुद्धिरपि प्रवृत्ति निवृत्त्योः नियामिका इति विषये विचारः क्रियते। बाधकालिक इच्छाजन्यं ज्ञानम् आहार्यम्, तदभिन्नं ज्ञानम् अनाहार्यम्। अर्थात बाधे सत्यपि इच्छया विषय सद्भावं विनापि यद ज्ञानं जायते तद आहार्यम्, तदभिन्नम् अनाहार्यम्। लोके अनाहार्य ज्ञानस्य अर्थात यथार्थ ज्ञानस्य च प्रवर्तकत्वं निवर्तकत्वं च दृष्टम्, परंतु शास्त्रे आहार्य ज्ञानस्यापि प्रवर्तकत्वं निवर्तकत्वं च स्वीकृतम्। अत्रार्थे पूर्वोत्तरा सिद्धम् इति सूत्रं प्रमाणम्। अतः अग्नि इति उदाहरणे प्लुते कृते प्लुतस्य असिद्धत्वात् इदुदे द्विवचनं प्रगृह्यम् इति सूत्रेण प्रगृह्य संज्ञा विधीयते। यतः प्लुतस्य सत्वेपि दीर्घबुद्ध्या प्रगृह्य संज्ञा सिद्ध्यति। सूत्रकारस्य पाणिनेः इच्छा मात्रेण प्लुताभावं स्वीकृत्य प्रगृह्य संज्ञा अत्र विहिता। अत्र अप्रवृत्तेः उदाहरणं भवति हरेयव इति। अत्र यचो यवायावः इति सूत्रेण अयादेशे लोपः साकल्यस्य इति यकारस्य लोपो भवति। ततः हर अव इति स्थिते आद्गुणः इति सूत्रेण गुणः प्राप्नोति, परन्तु आद्गुणः इति सूत्रदृष्ट्या त्रैपादिकस्य लोपः साकल्यस्य सूत्रस्य असिद्धत्वात् कृतस्यापि लोपस्य अकृतत्वम् इति मत्वा गुणादेशो न भवति। तथा च शास्त्रे आहार्य बुद्धिरपि प्रवृत्ति निवृत्त्योः नियामिका। अधुना कार्यसिद्धत्व पक्षः उपस्थाप्यते। पूर्वत्रासिद्धम् इति सूत्रेण असिद्धत्वं प्रतिपाद्यते। तेन कार्यस्य सिद्धत्वम् अथवा शास्त्रस्य सिद्धत्वम् इति पक्षद्वयं व्याख्याकारैः विवेचितम्। यदा शास्त्रविहितं कार्यं प्रति शास्त्रविहितकार्यस्य सिद्धत्वं प्रतिपाद्यते तदा कार्यासिद्धत्वपक्षः समागच्छति। अयं पक्षः प्रक्रियाकौमुदीकारैः अंगीकृतः। एवंच हरे अव इत्यत्र आद्गुणसूत्रेण प्राप्तस्य गुणादेशस्य प्रतिषेधः कृतः यकारलोपकार्यस्य असिद्धत्वम् अंगीकृत्य। अधुना शास्त्रासिद्धत्वपक्षः उपस्थाप्यते। यदा शास्त्रदृष्ट्या शास्त्रस्य नाम सूत्रस्य असिद्धत्वं बोध्यते तदा शास्त्रासिद्धत्वपक्षः समागच्छति। अयं पक्षः दीक्षितनागेशादिभिः स्वीकृतः। महाभाष्यकारेण पक्षोऽयं सिद्धान्तितः। यथा मनोरथ इत्यत्र मनस्युक्तरथ इत्यत्र ससोजुषरुः इति सूत्रेण ऋत्वे मनर्युक्तरथः इति जाते हसीच इति सूत्रेण रेफस्य उत्तम प्राप्नोति। एवं च रोरी इति सूत्रेण रेफस्य लोपः प्राप्नोति। अत्र शास्त्रासिद्धत्व पक्षं समाश्रित्य
पूर्वत्रा सिद्धम इति सूत्रेण रोरी इत्यस्य सिद्धत्वात् अप्रवृत्तौ हसि च सूत्रेण उत्वे गुणे च मनोरथ इति रूपम निष्पन्नम भवति। कार्य सिद्धत्व पक्षे तु रोरी इति लोपे जाते रेफस्य अभावात् रेफस्य असत्वात् रेफस्य अविद्यमानत्वात् तत्र असिद्धत्व विधानेपि न किमपि फलम्। कार्य सिद्धत्व पक्षे दोषः प्रदर्श्यते। अधुना कार्य सिद्धत्व पक्षे अमु इत्यादि रूपम न सिद्ध्यति। अदशब्दात् प्रथमा विभक्तौ द्विवचने औ प्रत्यये सकारस्य अत्वे कृते अद औ इति स्थिते परत्वात् अदोषोषे दादोर्दोमः इति सूत्रेण मुत्वे अमु औ इति जाते अतो गुणे इति सूत्रेण पररूपम न प्राप्नोति। पूर्वत्रा सिद्धम सूत्रेण त्रैपादिकस्य मुत्वस्य सपाद सप्ताध्यायीस्त पररूप कार्य दृष्ट्या असिद्धत्व विधाने अपि देवदत्त हंतृहत न्यायेन स्थानिनः अकारस्य अवस्थान अभावात् असत्वात् परेण अकारेण सह पररूपम न स्यात् अकारः श्रूयेत एवं च अमु इति रूपम न सिद्ध्यति। देवदत्त हंतृहत न्यायः आलोच्यते। अस्य न्यायस्य अयम् अर्थो यत् देवदत्तस्य हंता केनचित् हतः परंतु अनेन हतस्य देवदत्तस्य उज्जीवनं न भवति। देवदत्तः हतः तस्य हंतापि केनचित् हतः द्वयोः हननेन कस्यापि एकस्य जीवनं न लभेत। एवं च अनेन न्यायेन मुत्वेन अपहृतस्य अकारस्य असिद्धत्व विधाने अपि मुत्वस्य निवृत्तौ अपि निवृत्तस्य अकारस्य सद्भावः भवितुं नार्हति। एवं च कार्यकालपक्षे पररूपापत्तिः दोषः प्रदर्शितः। मुत्वस्य विधानात् प्राक् तस्य असिद्धत्वं न युक्तम् इति पक्षः विविच्यते। यदि मुत्व विधानात् प्राक् पररूपं प्रति मुत्वस्य असिद्धत्वं विधीयते तदा पररूपे अमु इति रूपं सिद्ध्येत। एवं च कार्य सिद्धत्व पक्षेपि न कोऽपि दोषः स्यात् इति प्रश्नः आगच्छति। वस्तुतः इदं मतं न समीचीनम्। असिद्धं भवति निष्पत्ति अभाव रूपम्। मुत्वस्य निष्पत्ति अभावेन निष्पत्ति अभावस्य आरोपः कुत्र स्यात्? सर्वदा आरोपः कस्मिंश्चित् अधिष्ठाने भवति। शुक्तिकायां सत्यां रजतम् आरोप्यते, रजौ सर्पः आरोप्यते। शुक्तिकायाः अभावे रजतस्य आरोपः न संभवति। एवं च रजोः अभावे सर्पस्य आरोपः अपि न संभवति। अतएव सर्वाधिष्ठानतया कल्प्यमाने ब्रह्मणि जगतौ अध्यासः न तु शून्ये इति अद्वैत वेदान्तिनः कथयन्ति। अतस्मिन् तद्बुद्धि अध्यासः। अतः असिद्धत्व आरोपाय प्रथमं मुक्तकार्यस्य भूत्वकार्यस्य प्रवृत्तिः आवश्यकी।
शास्त्रासिद्ध पक्षेतु शास्त्र दृष्ट्या मुत्य विधायक शास्त्रस्य एव असिद्धत्वात् पूर्वं पररूपे वृद्धौ पश्चात उत्वे मत्वे च अमु इति रूपम निष्पन्नम। अतः शास्त्रासिद्धत्व पक्षे न दोषः। शास्त्रासिद्धत्व पक्षे सूत्र प्रवृत्ति व्यवस्था विविच्यते। यत्र त्रैपादिकस्य शस्त्रस्य पूर्वमेव निमित्तमस्ति अंतरंगत्वात् तत्र तस्य सूत्रस्य पूर्वं प्रवृत्ति स्यात् ततः परं सापादिकस्य पूर्वत्रैपादिकस्य वा प्रवृत्ति भवेत्। अनेन कार्यासिद्धत्वमेव आश्रयणीयं न तु शास्त्रासिद्धत्वम् इति पुनरपि शंका आगच्छति। वस्तुतः एतादृशी शंका न करणीया। शास्त्रासिद्धत्व पक्षेपि यत्र अंतरंगत्वात् तन्निमित्तस्य एव त्रैपादिकस्य प्रथमं प्रवृत्ति भवति तस्मिन् स्थले तस्य सूत्रस्य प्रवृत्तिरेव न जाता। स्थानिनी निवृत्ति बुद्धे अपि विरह एवं च प्रवर्तमानं कार्यं पूर्वं याते आदेशे एव भवति तत्रैव स्थानी बुद्धि स्यात्। लक्ष्ये जातत्व बुद्धेः अपि अभावः कल्पितः। यथा चाकचक्य दोषवशात् सुक्ति खंडं पश्यन् पुरुषः रजतम् इति जानाति किंतु रजत रूपेण प्रतीयमानं तद् न रजत किंतु सुक्ति खंडमेव। सुक्तिमेव भ्रमवशात् दृष्टिदोषवशात् वा विषयान्तरम् अवगाहति तथात्रापि स्थानी बुद्ध्या जायमानं कार्यं स्थानिनी एव जायते। यत्र पूर्वपरशास्त्रयोः सहैव प्रवृत्तिः तत्र परस्य त्रैपादिकस्य अप्राप्तिरेव भवति। पूर्वत्रा सिद्धमिति सूत्रेण निष्पत्ति अभावत्व आरोपेण अप्रवृत्तिरेव कल्पिता। पूर्वत्र न इत्येव सूत्रमस्तु इति शंका प्रदर्श्यते। पूर्वत्रा सिद्धम इति सूत्रस्य स्थाने पूर्वत्र न इत्येव सूत्रमस्तु। पूर्वत्र जातस्य तत्काल प्राप्तस्य च निषेधः इति अर्थ स्वीकारे लक्ष्य सिद्धिर् भविष्यति लाघवम् अपि स्यात् इति शंका आगच्छति। परशास्त्रस्य असिद्धत्व आरोपापेक्षया पूर्वत्र न इति करणीयम्। एवं च पूर्वत्र कर्तव्ये परम न प्रवर्तते इति अर्थः स्यात् तथा च आरोपः व्यर्थः स्यात्। अधुना समाधानं क्रियते। वस्तुतः नायं न्यासः युक्तः यतः परस्य सूत्रस्य प्राप्तिवेलायां पूर्वस्य सूत्रस्य प्राप्तेः अभावात् निषेधः न संभवति। परस्मिन् सूत्रे कृते तु कार्ये ततः सापादिके पूर्वत्रैपादिके कार्ये कर्तव्ये जातस्य कार्यस्य निषेधो न संभवति। भुक्तवन्तं प्रति मा भुङ्क्तः इति न्यायेन निषेधो व्यर्थ एव। कार्योत्पत्तेः प्रागेव निषेधे प्रयोजनम् अस्ति। जाते तु कार्ये निषेधः व्यर्थः। तथा च राजन्युक्तश्वः इति दशायां
कस्यापि पूर्वशास्त्रस्य सापादिकस्य त्रैपादिकस्य वा अप्राप्त्य पूर्वत्र न इति निषेधशास्त्रस्य प्रवृत्तिर्न भवति। ततः न लोपः प्रातिपदिकन्तस्य इति सूत्रेण पूर्वं न लोपः जातः। न लोपोत्तरं राजायुक्त अश्वः इति स्थिते अकस्सवर्णे दीर्घः इति सूत्रेण दीर्घे कर्तव्ये भुक्तवन्तम् इति न्यायेन पुनः निषेधशास्त्रस्य अप्रवृत्तौ राजास्वः इति रूपं सिद्ध्यति। तदर्थं न लोपः सुप्स्वर संज्ञातुक विधिषु इति नियमस्य कापि आवश्यकता नास्ति। अतः न लोपः सुप्स्वर संज्ञातुक विधिषु इति सूत्रारंभो व्यर्थः स्यात्। यदि न लोपः इति सूत्रं मास्तु इति उच्यते तदा राजन्युक्तभ्याम् इति दशायां न लोपे जाते ततः निषेधस्य प्रवृत्तौ सुपिच इति सूत्रेण दीर्घादेशः प्राप्नोति। तथा च राजभ्याम् इति प्रयोग न स्यात्। यदि पूर्वशास्त्र विषयत्व संभावनायां परम न प्रवर्तते इति अर्थः स्वीक्रियेत तर्हि राजभ्याम् इत्यादौ सुपिच सूत्रेण दीर्घविधि संभावनायां पूर्वत्र न इति सूत्रेण परस्य न लोपसूत्रस्य निषेधे न लोपस्य अभावात् राजभ्याम् इति सूत्रं न सिद्ध्येत्। तस्मात् पूर्वत्र न इति सूत्रं न करणीयम्। इत्थं पूर्वत्रासिद्धम् इति सूत्रस्य व्याख्यानं सम्पन्नम्। अधुना अस्य पाठस्य मुख्यांशः उपस्थाप्यते। पूर्वत्रासिद्धम् इति अधिकारसूत्रम्। यदि विधिसूत्रं स्यात् तर्हि सपादसप्ताध्यायीं प्रति त्रिपादी असिद्धा इत्येव अर्थः स्यात्। अधिकारसूत्रे तु सपादसप्ताध्यायीं प्रति त्रिपादी असिद्धा। त्रिपाद्यामपि पूर्वं प्रति परं शास्त्रम् असिद्धम् इति अर्थः भवति। विधिसूत्रैकवाक्यतया बोधजनकत्वम् अधिकारत्वम्। अधिकरणम् अधिकारः अथवा अधिक्रियते उत्तरोत्तरं संबध्यते इति अधिकारः। सप्तानाम् अध्यायानां समाहारः सप्ताध्यायी। पादेन सहिता सप्ताध्यायी सपाद सप्ताध्यायी। त्रयाणां पादानां समाहारः त्रिपादी। पूर्वत्र इत्यत्र यस्य च भावेन भावलक्षणम् इति सप्तमी। अधिकारसूत्रस्य प्रयोजनं गोधूमान् इति रूपसिद्धि। त्रिपाद्यां विप्रतिषेधे परं कार्यम् इति सूत्रं न प्रवर्तते। विधिसूत्रेण साकम् अस्य वाक्यैकवाक्यतया अन्वयो भवति। असिद्ध शब्दस्य अर्थो भवति अनिष्पन्नम् अप्रवृत्तं वा शास्त्रविहितं कार्यं प्रति शास्त्रविहितकार्यस्य असिद्धत्वं प्रतिपाद्यते। तदा कार्यासिद्धत्वपक्षः। सूत्रदृष्ट्या सूत्रस्य असिद्धत्वं बोध्यते तदा शास्त्रासिद्धत्वपक्षः। शास्त्रासिद्धत्वपक्षः सिद्धान्तितः भाष्यकारैः पूर्वत्र न इति सूत्रकरणे राजभ्याम् इति रूपं न सिद्ध्येत। एवं च न लोपः सुप्स्वर इत्यादि सूत्रं व्यर्थं स्यात्।